त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनं पूर्वायुषलिलानितक्षत्येकपदे अष्टापदे नवपदे परिवार परिवृतस्य श्री राजेन्द्र चोलेश्वरेण स्थापित वैभवाकारस्य सहस्रवर्षं गतस्य परमेश्वरस्य बृहन्नायिके अम्बासमेत भृगीश्वर परमेश्वरस्य प्रसादेन नमः सोमाय च रुद्राय च नमः शंखाय च वसुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च नमो हन्त्रे च हनीयसे नमो वयं वै श्रवणाय कुर्महे